निखिल जगति यस्याः प्रश्रुता दिव्यकीर्तिः विलसति खलु यस्यां वाङ्मयी वाग्विशाला सकल भविकभायां या रता विश्ववन्द्या सुरमुनिगणभूमौ राजतां भारती सा। दीपकवाक्येन रचितम् इदम्। स्वागतम् अत्र भवतां संस्कृतानुरागिणां श्रोतॄणाम् आकाशवाण्याः संस्कृतसाप्ताहिकी कार्यक्रमेऽस्मिन्। संस्कृतसाप्ताहिककार्यक्रमस्य नूतनम् अङ्कम् आदाय अद्य उपस्थिता अहं कार्यक्रमप्रस्तोत्री साधना शर्मा। सर्वादौ जानन्ति खलु संस्कृतोत्सवः राष्ट्रियोत्सवश्च प्रचलति। अतः शुभकामनाः उभयोः दिवसयोः अस्माकं श्रोतृभ्यः। प्रियाः श्रोतारः, संस्कृतसप्ताहस्य परिचये श्रावणमासस्य पूर्णिमातिथौ भवति संस्कृतदिवसः। ततः 3 दिवसपूर्वस्मात् 3 दिवसानन्तरपर्यन्तं भवति संस्कृतसप्ताहः। अद्य संस्कृतसप्ताहस्य 5मः दिवसः। अतः 5मे दिवसे सुभाषितमाध्यमेन शुभकामनाः प्रयच्छति अस्माकं सहयोगिनी डॉक्टर लता आर्य वशिष्ठः। शृण्वन्तु तावत्। भाषा सुमुख्या मधुरा दिव्या गीर्वाण भारती तस्यां हि काव्यं मधुरम् तस्मादपि सुभाषितम्। सभी भाषाओं में सबसे मुख्य, मधुर और दिव्य देव भाषा संस्कृत है। उसमें भी काव्य और काव्य में भी सबसे मधुर सुभाषित वचन होते हैं। आहा, श्रुतं खलु? उक्तमेव, मधुरभाषा संस्कृतं, मृदुलभाषा संस्कृतं, मृदुल मधुर मनोहरामृत तुल्य भाषा संस्कृतम्। मधुरं किं भवति? अच्युताष्टकं प्रस्तौति नरेन्द्र दत्त सीमवालः प्रसंगांशे। अधरं मधुरं वदनं मधुरं नयनं मधुरं हसितं मधुरं हृदयं मधुरं गमनं मधुरं मधुराधिपते रखिलं मधुरं मधुराधिपते रखिलं मधुरं वचनं मधुरं चरितं मधुरं वसनं मधुरं वलितं मधुरं चलितं मधुरं भ्रमितं मधुरं मधुराधिपते रखिलं मधुरं मधुराधिपते रखिलं मधुरम्। रमणीया मधुरा च प्रस्तुतिः। इह संसारे बहु दुस्तारे कृपया पारे पाहि मुरारे। सम्प्रति सांसारिकीं वार्तां श्रावयति अस्माकं सहयोगिनी डॉक्टर सुषमा कुमारी। केन्द्रीय गृह सहकारिता मंत्री अमित शाह नवदिल्ल्यां ग्रामीण सहकारी बैंकीय राष्ट्रीय सम्मेलनं समुद्घाटितवान्। भारत ब्रिटेन देशयोः मध्ये मुक्त व्यापार सन्धेः अन्तर्गतं 5म स्तरीय सम्भाषणं सुसम्पन्नं जातम्। जम्मू कश्मीरे वार्षिकी अमरनाथ यात्रा सम्पन्ना। 3 श्रद्धालवः पवित्र शिव गुहायाः दर्शनं कृतवन्तः। शिक्षा कौशल विकास मन्त्रिणा धर्मेन्द्र प्रधानेन, क्रीडा मन्त्रिणा अनुराग ठाकुरेण च नवदिल्ल्यां युवा संवाद सम्मेलनं सम्बोधितम्। प्रधानमन्त्रिणोक्तं यत् हर घर तिरंगा अभियान अन्तर्गतं संवर्धित उत्साहपूर्वकं भागग्रहणं देशस्य एकतायाः अखण्डतायाश्च प्रतीको वर्तते। नवदिल्ल्यां 4थी भारत बांग्लादेश वार्षिक रक्षा वार्ता आयोजिता। बर्मिंघम प्रान्ते 22तमेषु राष्ट्रमण्डलीय क्रीडासु भारतदेशेन आहत्य 22 स्वर्णपदकान् समेत्य 61 पदकानि विजितानि। एतेन सहैव क्रीडानां समापनम् अपि जातम्। श्रुताः, अस्माभिः वार्ताः
प्रियाः श्रोतारः, अद्य अस्माभिः सह संवादाय समुपस्थिताः सन्ति जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालये दर्शनशास्त्रस्य सहायकः आचार्यः कौशलेन्द्र दास इति दीक्षित नाम्ना जगति प्रसिद्धः। साक्षात्कारं साधयति अस्माकं सहयोगी सुनील जोशी। सामाजिक संचार जालेषु अहर्निशं संस्कृतस्य प्रसारकः, नित्यं भारतीय दर्शन शास्त्रस्य अनुशीलनकर्ता, विशिष्टाद्वैत दर्शन शास्त्रस्य विपुल रहस्य प्रकाशकः, राजस्थान स्थितस्य जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य दर्शन विभागस्य अध्यक्षचरः शास्त्री कौशलेन्द्र दासः इति अपरनामधेयः महेश शर्म वर्यः अस्ति अद्य आकाशवाण्याम् अस्माकम् अतिथिः। विशिष्ट संवादाय शास्त्रीवर्य प्रणम्यते भवान्। नमस्काराः। सर्वेभ्यो नमो नमः। अत्र आगत्य मनसि हर्षातिरेको जायत। सर्वेभ्यः श्रोतृभ्यः मम नमस्कारः। शास्त्रीवर्य, अस्माकं भारतीयानां कृते गौरवास्पदः विषयः अस्ति यत् सद्यः एव प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना पूज्य भगवत्पादानां श्री रामानुजाचार्याणाम् उत्तुंगा प्रतिमा एका हैदराबाद नगरे जनानां दर्शनार्थम् अस्ति लोकार्पिता। वस्तुतः कीदृशी आसीत् श्री रामानुजाचार्याणां लोकदृष्टिः? अस्माकं वैदिक सनातन धर्म परम्परायां वर्तते श्रीमद्भगवद् रामानुजाचार्याणाम् अनुपमं स्थानम्। शास्त्रेषु तेषां पाण्डित्यं तु अद्वितीयम् आसीदेव, परं शास्त्रानुरूपा तेषां यल्लोकदृष्टिरासीत् सापि अनुपमा अत्युत्तमा च। अतएव वेदमूलको योऽयं विशिष्टाद्वैतसिद्धान्तः आचार्यपादैः प्रतिपादितः प्रचारितश्च तत्सिद्धान्तस्य वैशिष्ट्यमेवास्ति यत् तत्र सर्वेषां जनानां भक्तौ प्रपत्तौ च अधिकारः वर्तते। लोकरक्षैकदीक्ष परमकारुणिक भगवन् नारायण प्रचोदितः आदिशेषावतारभूतः भगवान् श्रीरामानुजाचार्यः सर्वशास्त्रार्थसारगर्भं व्यासबोधायन टङ्कद्रमिड गुहदेव नाथमुनि यामुनादि महर्षि व्याख्यानानुगुणं शरणागतिरहस्यं सर्वेभ्यः जनेभ्यः उद्घाटयामास। भगवत्प्राप्तौ सर्वेषां शक्तानाम् अशक्तानां नरनारीणाम् अधिकारोऽस्ति। अतः नास्त्यत्र कश्चन सन्देहलेशावसरः यत् श्रीरामानुजाचार्याः महान्तः आचार्याः युगद्रष्टारः ब्रह्मसूत्र श्रीभाष्यकाराश्चासन्। शास्त्रीवर्य, यथा भवता सामाजिक सौहार्दस्य बन्धुत्वस्य च विषये प्रतिपादितानि पूज्य भगवत्पादानां श्रीरामानुजाचार्याणां वचनानि, तथैव तेषां दार्शनिक मनीषा कीदृशी आसीत् तत् विषये अपि बोधयतु कृपया। शोभनं। वयं जानीम एव यत् भारतीयास्तिकदर्शनेषु भगवद्बादरायण प्रणीतं वेदान्तदर्शनं श्रेष्ठताम् आप्नोति। श्रीमद्भगवद् रामानुजमुनिः किल काश्मीरदेशस्थ सरस्वतीपीठस्थलगमनदशायां भगवत्या सरस्वत्या कप्यास श्रुत्यर्थपरीक्षणपूर्वकं तद्योग्यताम् अभिवीक्ष्य भवत एव भाष्यकरणयोग्यतास्ति, भाष्यकार संज्ञापि भवत एव युक्ता, अतः शारीरक मीमांसा शास्त्रस्य भाष्यं त्वं कुरु इति भगवत्या सरस्वत्या काश्मीर प्रदेशे दत्तभाष्यकार संज्ञाः पश्चादेव ब्रह्मसूत्राक्षरानुगुणं श्रीभाष्यं चकार आचार्यपादः इति प्रसिद्धमेव। तत्र तस्मिन् श्रीभाष्ये आचार्यपादैः विशिष्टाद्वैतसिद्धान्तः प्रतिपादितः। तस्मिन् विशिष्टाद्वैतसिद्धान्ते त्रीणि तत्त्वानि सन्ति, चित् अचित् विशिष्टं च। तत्र चित् जीवः, अचित् प्रकृतिः, चिद् अचिद्भ्यां विशिष्टं तत्त्वं ब्रह्म च। तच्च ब्रह्म सकल हेय प्रत्यनीकं सगुणं विद्यते। श्री भू नीलानायकः श्रीमन्नारायणः एव जगत्कारणमस्ति। स भक्ति प्रपत्तिभ्यां प्रसन्नः, स एव स्वप्राप्तौ उपायः। भगवत् सायुज्य प्राप्तिरेव मोक्षः। अतः अस्माभिः वक्तुं शक्यते यत् भगवत्पादैः योऽयं विशिष्टाद्वैतसिद्धान्तः प्रतिपादितः तद् विशिष्टाद्वैतसिद्धान्तः
सकल उपनिषद सार रूपेण अस्माकं मध्ये आचार्यपादैः स्थापितः। शास्त्रीवर्य विशिष्टाद्वैत दर्शनम् आत्मसात्कृत्य कथं समसामयिक समस्यानां निराकरणं भवितुं शक्नोति इति विषये अपि अस्मत्श्रोतृजनाः प्रबोधयतु कृपया। वस्तुतः सामाजिक समस्यानां समाधानं भवति समदृष्ट्या। गीतायामपि अस्माभिः प्राप्यते पंचमाध्याये यत् तत्र विद्या विनय सम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिताः समदर्शिनः। वस्तुतः यदा अस्माकं नेतारः जनाश्च समदर्शिनः भवन्ति तदैव सर्वासां समस्यानां निराकरणं भवेत्। दृष्टिरियं केन प्राप्यते? दृष्टिरियं भगवत्पाद रामानुजाचार्यैः एव अस्माभिः प्राप्यते। तेषां शिष्येषु नानाजात्युत्पन्नाः जनाः आसन् ये भक्तिप्रपत्तिभ्यां भगवत्सायुज्यं प्राप्तवन्तः। अद्यापि तेषां लोकोपकारकं वचनम् अपेक्षते अस्माभिः, येन समाजे परस्परं सामञ्जस्यं भवेत्। श्रीरामानुजाचार्याणां लोकोत्तरं जीवनं समता संदेश प्रसारकम् एव आसीत्। अतः भाग्यनगरे सद्य एव स्थापिता इयं प्रतिमा समता प्रतिमा इति नाम्ना विज्ञायते। रामानुजाचार्याणां यद् आदेशः वर्तते, यद् निर्देशः अस्ति, तत् स्वीकृत्यैव समाजे समतायाः सिद्धिर्भविष्यति इति मे दृढीहान् विश्वासः। अन्ते च श्लोकेनानेन भगवन्तम् आचार्यपादं श्रीमद् रामानुजमहामुनिं प्रणम्य विरमामि। सर्वदेश दशाकालेष्वव्याहत पराक्रमा रामानुजार्य दिव्याज्ञा वर्धताम् अभिवर्धताम्। रामानुजार्य दिव्याज्ञा प्रतिवासरमुज्ज्वला दिगन्तव्यापिनी भूयात् सा हि लोकहितैषिणी। सा लोकहितैषिणी आचार्य दिव्याज्ञा वर्धताम् सततम् अभिवर्धताम्। शास्त्रीवर्य पूज्य भगवत्पादानां श्री रामानुजाचार्याणां जन्म सहस्राब्दस्य महदुल्लासस्य अवसरे निश्चयेन भारतीय समाजः किञ्च वैश्विक समाजः समता मूलक सिद्धान्त ज्ञानेन पुनः अस्ति प्रफुल्लितः। भवता निजगिरा अस्माकं बोधाय पूज्य भगवत्पादानां विषये निगदिता, अतः वयं धन्यधन्याः जाताः। भवते आकाशवाणी पक्षतः हार्दाः धन्यवादाः। नमो नमस्ते। धन्यवादाः, नमस्कारः। विजयते आचार्यः, जयतु संस्कृतम्। अब हर घर की छत पर शान से फहरेगा तिरंगा, गुनगुनाए जाएंगे नव विकास के गीत। आन बान शान का प्रतीक राष्ट्रध्वज तिरंगा। आइए आजादी के अमृत महोत्सव के पावन अवसर पर इस स्वाधीनता दिवस हर घर फहराते हैं तिरंगा और लेते हैं भव्य और सशक्त भारत के निर्माण का संकल्प। आइए हर घर फहराएं तिरंगा। श्रुतः अस्माभिः साक्षात्कारः ज्ञानप्रदः आसीत् खलु। उक्तमेव सकल लोक माने सहुने वन्दे निन्दान करे के नीरे। इदानीं सकल लोकेस्मिन् संस्कृताय किं किं चलति वदति अस्माकं सहयोगिनी डॉक्टर सुषमा कुमारी। विज्ञान विषयाधारितं विश्वस्य प्रथमं संस्कृत चलचित्रं यानम् इति नामधेयम् अगस्त मासस्य 21 दिनाङ्कं चयनित दर्शकानां समक्षं प्रदर्शयिष्यति। केन्द्रीय संस्कृत विश्वविद्यालये समायोजितः संस्कृत सप्ताह महोत्सवः अमृत भारते वैभवं नामधेयः इति कार्यक्रमः अध्यक्षस्य आचार्य श्रीनिवास वरखेडी वर्यस्य अध्यक्षताम् आयोजितः। अगस्त मासे 15 दिनाङ्कं यावत् कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये आन्तर्जालिक व्याख्यानं संस्कृत साहित्ये राष्ट्रियं चिन्तनम् इति विषयाधारितं संस्कृत सप्ताह महोत्सवः आयोजयिष्यति। शिक्षा मन्त्रालयः, भारत सर्वकारः, केन्द्रीय संस्कृत विश्वविद्यालयः अथ च श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयः इत्येतेषां संयुक्त तत्त्वावधाने समायोजितः संस्कृत दिनोत्सवः। श्रुताः अस्माभिः संस्कृतवार्ताः। इदानीं सर्वत्रैव संस्कृत सप्ताहः प्रचलति। संस्कृत वार्ता इदानीं
सर्वत्रैव प्रचलति। इदानीं बालमनोवल्लरी भागे प्रस्तूयते एका कविता भाति मे भारतम्। स्वर्गीय रमाकान्त शुक्ल महोदयैः प्रस्तुतं गीतम् इदम् उत्कर्ष महोत्सवस्य अवसरे। मोदतां वर्धतां राजतां भारतम् शोषितो नात्र कश्चित् भवेत् केनचित् व्याधिना पीडितो नो भवेत् कश्चन नात्र कोऽपि व्रजेत् दीनतां हीनतां मोदतां मे सदा पावनं भारतं भाति मे भारतं भाति मे भारतं भूतले भाति मे नारतं भारतम्। श्रुतम् अस्माभिः गीतम् एक भारत श्रेष्ठ भारत इत्यंशे संस्कृत हिंदी नेपाल भाषासु पञ्चवाक्यं प्रस्तौति अस्माकं सहयोगिनी मुदिता वेतालः। प्रथमं वाक्यमस्ति श्रावण मासस्य पूर्णिमायां संस्कृत दिवसः आमान्यते। पहला वाक्य है श्रावण मास की पूर्णिमा को संस्कृत दिवस मनाया जाता है। नेपाली में साउन महीना को पूर्णिमा का दिन संस्कृत दिवस मनाइन्छ। द्वितीयं वाक्यमस्ति अस्मिन् दिने जगति विविधाः सांस्कृतिक कार्यक्रमाः आयोज्यन्ते। दूसरा वाक्य है इस दिन विश्व में अनेक सांस्कृतिक कार्यक्रम आयोजित होते हैं। नेपाली में यस दिन विश्वमा अनेकौ सांस्कृतिक कार्यक्रमहरू आयोजित गरिन्छ। तृतीयं वाक्यमस्ति आकाशवाण्याम् अपि संस्कृत दिवसे कार्यक्रमाः भवन्ति। तीसरा वाक्य है आकाशवाणी में भी संस्कृत दिवस को कार्यक्रम आयोजित होते हैं। नेपाली में आकाशवाणीमा पनि संस्कृत दिवसमा कार्यक्रमहरू आयोजित हुन्छन्। चतुर्थं वाक्यमस्ति श्रावण पूर्णिमायाम् एव रक्षा बंधन पर्व आचर्यते। चौथा वाक्य है श्रावण पूर्णिमा के दिन ही रक्षा बंधन पर्व मनाया जाता है। नेपाली में साउने पूर्णिमा का दिन रक्षा बंधन पर्व मनाइन्छ। पंचमं वाक्यमस्ति सर्वेभ्यः श्रोतृभ्यः आकाशवाण्याः पक्षतः संस्कृत दिनस्य रक्षा बंधनस्य च शुभाशयाः। पांचवा वाक्य है सभी श्रोताओं को आकाशवाणी की ओर से संस्कृत दिवस और रक्षा बंधन की शुभकामनाएं। नेपाली में सबै श्रोतागणहरूलाई आकाशवाणी को पक्षबाट संस्कृत दिवस र रक्षा बंधन पर्व को शुभकामना। धन्यवादाः। श्रुतं वाक्यम् मे गॉड द बॉन्ड बिटवीन दीज टू नेशंस बी इनकम्पैरेबल। सांस्कृतिक भाषिकी ऐतिहासिकी समानता विद्यते भारत नेपालयोः देशयोः। सम्प्रति सप्ताहस्य ऐतिहासिकं क्रमं श्रोतुम् आन्वीक्षिकी प्रभागं प्रति सरामः। जानीमः इदानीम् 8 दिनाङ्कतः 14 दिनाङ्कं यावत् अगस्त मासस्य किं किम् अभूत्। 8 दिनाङ्के महात्मा गान्धिना कृतः प्रारम्भः भारत छोड़ो अभियानस्य। 9 दिनाङ्के विश्व आदिवासी दिवसः आसीत्। मुहर्रमः अपि आसीत्। 10 दिनाङ्के चतुर्थ राष्ट्रपतेः वीवी गिरेः जन्म अभवत्। 11 दिनाङ्के खुदीराम बोसस्य उद्बन्धन मृतः। 12 दिनाङ्के अन्ताराष्ट्रिय युव दिवसः आसीत्। 14 दिनाङ्के च देशः द्वयोः देशयोः विभक्तः पाकिस्तान भारत देशयोः। समागता अस्ति अवसानवेला। अयि सुहृद्वर्याः प्रियाः श्रोतारः भवन्तः कार्यक्रमस्य सम्बद्धान् अनुभवान् अस्मभ्यं ईमेल माध्यमेन प्रेषयितुम् अर्हन्ति। अस्माकं ईमेल सङ्केतः वर्तते sanskritsaaptahiki@gmail.com sanskritsaaptahiki@gmail.com। आगामिनि सप्ताहे अस्मिन् एव समये नूतनम् अङ्कम् आदाय पुनः उपस्थापयिष्यामः। तावत् पर्यन्तं सर्वेभ्यः सादरम् अभिवादनम्। शुभं मङ्गलम्।